सुदां पदये नमो नमो सुराय क्षेत्राणां पदये नमो नमो सुताय अन्त्ये वनानां पदये नमो नमो हिरण्यवाहवेसेनान्ये दिशां च पदये नमो नमो वृक्षेभ्यो देवनानां पदये नमो नमो रोहिताय तपदये वृक्षाणां पदये नमो नमो उक्षय गोग्राय क्रन्दते पदीनां पदये नमो नमो भोजे वारिवृताय गदीनां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो उच्चैर्गोग्राय क्रन्दयते पतीनां पदये नमो नमो वाणिजाय कक्षाणां पदये नमो नमो उच्चै गोग्राय ग्रन्थयते पतीनां पदये नमो नमो गृणाय तया धापते तद्वानां पदये नमो नमो गदाय तद्वादानां पदये नमो नमो व्याधिनीनां पदये नमो नमो निकङ्गिले ककुभाय सेनानां पदये नमो नमो निचरवे परिचरायरण्यानां पदये नमो नमो वञ्चते परिवञ्चते सायुणां पदये नमो नमो निकङ्गिले कुतिमते तस्कराणां पदये नमो नमो गुरुता गुरुतां पदये नमो नमो नक्तञ्च वृद्धो पदये नमो नमो उद्निकिटे गिरिचराय कुलञ्चानां पदये नमो नमो एकेद्भ्यो धन्वाय भिचवो नमो नमो आतन्वानेभ्यः वृद्धान्भ्यचवो नमो नमो आयसद्भ्यो सद्भ्यचवो नमो नमो विसृजद्भ्यो विरुचवो नमो नमो धनवृचवो दागिरुचवो नमो नमः शयानेभ्यः आसिनेभ्यचवो नमो नमो ध्याभ्यचवो नमो नमः सभाभ्यः सभापतिभ्यचवो नमो नमो स्वेभ्यो स्वपतिभ्यचवो नमो नमो व्याधिनेभ्यो विधिभ्यचवो नमो नमो उगणाभ्यस्त्रिगुङ्गृतेभ्यो गणेभ्यो गणपतिभ्यचवो नमो नमो भ्रातेभ्यो गणपतिभ्यचवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यचवो नमो नमो गृषेभ्यो गृषपतिभ्यचवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यचवो नमो नमः सेनाभ्यः सेनानिभ्यचवो नमो नमो रथेभ्यो रथेभ्यचवो नमो नमो रथेभ्योर्चवो नमो सङ्गृभ्यः सङ्गृभ्यचवो नमो नमो अर्भकेभ्यचवो नमो नमः नमः रथकारे भिषवो नमो नमः ऊलारेभ्यः कर्मारेभ्यचवो नमो नमो देवभ्यचवो नमः पुञ्जिटेभ्यचवो नमो नमः सन्व्योभ्यचवो नमो नमः स्वभ्यः सभापतिभ्यचवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो च भीमाय च नमो ग्रेवधाय नीलग्रीवाय सहस्राक्षाय श्रुतिकण्ठाय च नमः कपटिने च पुलकेशाय च नमः सहस्राक्षाय सतधन्वने च नमो गिरिशयाय च शिबिविष्टाय च मृदयस्वाय च वामनाय च नमो भरके च दवर्जे च नमो प्रियाय च नमो वार्ज्याय च गुरे च नमः अभियाय च नमो वेर्वर्कीय च वर्कीय च नमो वृक्षेभ्यो च नमः। च नमः उर्वर्जाय सुवर्जाय च पर्णसदाय च नमः उद्गुर च प्रकीच धन्व श्रीधीराय च नमः श्रीक्रियाय च श्रीप्रियाय च नमः उर्वर्चाय च सुर्वर्चाय च नमः पारणाय च।